ॐ गुरुभ्यो नमः नमः भ्यो नुते हरिश्रीगणपतये अभिघ्नमस्तु श्रीमद्भागवते द्वितीयस्कन्धे अष्टमोऽध्याय ॐ नमो भगवते वासुदेवाय राजोवाच चोदितो ब्रह्मन् गुणाख्याने गुणस्य जा यस्मै, यस्मै यस्मै यथा प्राह नारदो देवदर्शन एतद् वेदितुमिच्छामि तत्त्वं वेदविदम्बर हरेदद्भुतवीर्यस्य कथा लोकसुमङ्गलाः कथयस्त्वमहाभाग यथाहमखिलात्मनि कृष्णे निवेश्य निस्सङ्गम् मनस्त्यक्ष्ये कलेवरम् श्रद्धया नित्यम् दृणतश्च सुधिष्ठितम् कालेन नादिदीर्घेण भगवान् विशदे हृदि प्रविष्ट कर्णरन्ध्रेण स्वानाम्भावसरोरुगम् धुनोदिशमलम् कृष्ण सलिरस्य यथा शरद् धौदात्मा पुरुष कृष्णपादम् मूलं नुञ्चली मुक्तसर्वपरिप्लेश पान्थस्वचरणं यथा यदधातुमदो ब्रह्मन् देहारम्भोऽस्त्यधा यदृच्छया हेतुना वा भवन्तो जानते यथा आसीद्यदुतरात् पद्मम् लोकसंस्थानलक्षणम् यावानयं वै पुरुष यत्ता वय वै पृथ तावानसाधि प्रोक्त संस्था वयभवानि वा अजस्कृयति भूतानि भूतात्मा यदनुग्रहात् ददृशेन तत् रूपम् स चापि यत्र पुरुषो विश्वस्तितुवाप्ययाम् मुक्त्वात्ममाया मा एषा शेते सर्वगुहाशया पुरुषावयवैर्लोकाः सबालाः पूर्वकल्पिताः लोकैरनुष्यावयवाः सबालै शुश्रुवान् या वा कल्पो विकल्पो वा यथाकालोऽनुमीयते भूतभव्यभवच्छब्द कालस्यानुगतिर्यादो लक्ष्यतेऽन्मी बृहत्य मे यावत्यः कर्मगदयो यादृश्यस्मिन् कर्मसमावायो यथायेनोपगृह्यते गुणानाम् गुणिनाम् चैव परिणामपीप्सदाम् भूपातालकपुभुव्योमग्रहनक्षत्रभूभृताम् सरिसमुद्रद्वीपाना सम्भवश्चैदोकसा प्रमाणमण्डघोषस्य बाक्याभ्यङ्गरभेद महदाञ्चानुगरितम् वर्णाश्रमविनिश्चया युगानि युगमानञ्च धर्मो यश्च युगे युगे अवतारानुगरितं यदाश्चर्यतमम् नृणां साधारणो धर्म विशेषश्च यादृश श्रेणीनां जादर्षीणां च धर्मकृच्छ्रेष् जीवताम् तत्त्वानां परिसङ्ख्यानं लक्षणं हेतुलक्षणम् पुरुषाराधनविधिरयोगस्याध्यात्मिकस्य च योगेश्वरैश्वर्यगतिर्लिङ्गभङ्गस्तु योगिनां वेदोपवेदधर्माणाम् इतिहासपुराणयो सम्भवः सर्वभूतानां विक्रमप्रतिसङ्क्रम इष्टापूर्तस्य काम्यानां त्रिवर्गस्य ययो विधि यश्चानुशायिनां सर्ग पाखण्डस्य च सम्भव आत्मनो बन्धमोक्षोजव्यवस्थानं स्वरूपदा यदात्मतन्त्रो भगवन् विक्रीडत्यात्ममायया विसृज्य वायुधा मायामुदास्ते साक्षिवद्विभो सर्वमेधच्च भगवन् पृच्छदेव पूर्वज तत्त्वदोर्हस्त्युदाहर्तुम् प्रपन्नाय महामुने अत्र प्रमाण जीवन् परमेष्ठी यथात्मभूः परे चेहानुतिष्ठन्ति पूर्वेषाम् कृतम् न मे सवपरायन्ति ब्रह्मन्ननशदा अनशनादमि पिबदोच्युदपीयूषमन्यत्र पुपिताद्विजात् सूत उवाच स उवामन्त्रितो राज्ञा कथायामिति सत्पदेः ब्रह्मरातो भृशम् प्रीतो विष्णुरातेन संसदि प्राह भागवतम् नाम पुराणम् ब्रह्मणे भगवत्प्रोक्तं चक्रमे इति श्रीमद्भागवते महाप्राणे पालकमंस्यां संविधायां द्वितीयस्कन्धे प्रश्नविहर्नामाष्टममुय सर्वत्र गोविन्ददा सङ्गीयर्तनं